विष्णु ओम श्री गुरुभ्यो नमः हरि ओम ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम यातैषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृणया ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम याते रुद्रशिवा तनोर घोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम या विशुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसेः पुरुषं जगतो ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा न सर्वमिज्जगदयक्ष्मगुं सुमना असतो ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहितुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम असौ यस्ताम्रो अरुणवत बभ्रस्सु मङ्गलः ये चेमागुं रुद्राभितो दिक्षु श्रुता सहस्रशो वैशाखुं हेट ईमहे ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वा नोहन्तेभ्यो करन् नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम प्रमुञ्च धन्वनस्त्वमभयोरार्त्रियोर्जियां याश्च ते हस्तैषवः पराता भगवो वप ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम अवतत्यधनुस्त्वगुं सहस्राक्षशते शुधे दिशि दिशल्यानां मुखा शिवो नः सुमना भव ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम विद्यन्धनः कवर्तिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आधुरस्य निषङ्गधिः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम याते हेतर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमस्ते अस्त्वायुधाय नातताय धृष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो हिरण्यवाहवे सेनान्ये ईशाञ्च पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सस्पिञ्जराय कृषीमते पथीनां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो बभ्लुषाय विद्याधिनेन्द्राधां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव
ओम नमो हरिकेशायोपभीतिने पुष्टानां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो भवस्य हेत्यै जगतां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो रुद्राय तथा विधे क्षेत्राणां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सूताय हत्याय वदानां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो रोहिताय स्थपतये वृक्षाणां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो मंत्रिणे वाणिजाय कक्षाणां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः कृत्स्नवीताय धावते सत्वनां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सहमानाय व्याधिनीनां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो वञ्चते परिवञ्चते स्नायूनां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो निचेरवे परिचरायारण्यानां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सुरकाभिभ्यो जिघागुंसद्भ्यो उष्णतां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो शिवभ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः उष्णेशिने गिरिचराय कुरुञ्चानां पतये नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः शुभभ्यो धन्वाभ्यश्च भो नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमोऽस्याभ्यो विद्याभ्यश्च वो नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आसीनेभ्यः शयानेभ्यश्च वो नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सभाभ्यः सभापतिभ्यश्च वो नमः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः
ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नम उगणाभ्यस्त्रुकुंहतेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो गणेभ्यो गणपतिभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो रथिभ्यो रथेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो रथेभ्यो रथपतिभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः सेनाभ्यः सेनानिभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः कुलालेभ्यः कर्माणेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः इषुकृभ्यो धर्मकृभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो मृगयुभ्यश्वनेभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः श्वभ्यश्वपतिभ्यश्च वो नमः ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो भवाय च रुद्राय च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः शर्वाय च पशुपतये च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो नीलग्रीवाय च शितिकण्ठाय च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः कपर्दिने च व्युक्तकेशाय च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमः सहस्राक्षाय च शतधन्वने च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो गिरिशाय च शिपिविष्टाय च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो मीढुष्टमाय चेषुमते च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो ह्रस्वाय च वामनाय च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो बृहते च वर्षीयसे च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ॐ ह्रीं ह्रीं सौः शरवण भव ॐ नमो वृद्धाय च संवृद्धने च ॐ ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा
ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो अग्र्याय च प्रथमाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आशवे च जिराय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः शीघ्राय च शीघ्राय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः ऊर्म्याय च वस्वन्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः स्रोतस्याय च द्वीप्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो ज्येष्ठाय च कनिष्ठाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः पूर्वजाय च परजाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो मध्यमाय च पगल्भाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो जघन्याय च बुद्ध्नियाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सौभ्याय च प्रतिसर्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो याम्याय च क्षेम्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः उर्वर्याय च खल्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः श्लोक्याय च वसान्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो वन्याय च कक्ष्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः श्रवाय च प्रतिश्रवाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आशुषेणाय चाशुरथाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो भर्मिणे च वरुधिने च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो बिल्मिने च कवचिने च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः श्रुताय च श्रुतसेनाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो दुन्दुभ्याय च हरण्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो धृष्टवे च प्रभृशाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो दूताय च प्रहिताय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो निषङ्गिणे चेषु धिमते च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमस्तीक्ष्णेशवे चायुधिने च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः स्वायुधाय च सुधन्वने च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः श्रुत्याय च पथ्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः कात्याय च नीत्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सूत्याय च सहस्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो नाद्याय च वैशन्ताय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः कूप्याय च वट्याय च ओम ह्रीं ह्रीं सौः
शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो वर्ष्याय च भर्ष्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो मेघ्याय च विद्युत्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः ईध्रियाय च तप्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो वात्याय च रेश्म्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो वास्तव्याय च वास्तुपाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सोमाय च रुद्राय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमस्ताम्राय च अरुणाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः शंगाय च पशुपतये च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः उग्राय च भीमाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो अग्रे वधाय च दूरे वधाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो हन्त्रे च हनीयसे च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो वृक्षेभ्यो हरिकेशेभ्यः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमस्ताराय ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः शंभवे च मयो भवे च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः शंकराय च मयस्कराय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः शिवाय च शिवतराय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमस्तेभ्याय च कूल्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः भार्याय च भार्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः प्रतरणाय चोत्तरणाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आचार्याय च नाट्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः शिष्याय च फेन्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः सिगत्याय च प्रवाक्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः हिरण्याय च प्रपथ्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः किपुंशिलाय च क्षयणाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः कपर्दिने च पुनस्तये च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो गोष्ठ्याय च गुह्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमस्तव्याय च गेह्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः काट्याय च गह्वरेष्ठाय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो हृदयाय च निवेश्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः पागुं सव्याय च रजस्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः शुष्ट्याय च हरित्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव
ओम नमो लोप्याय च लोप्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः ऊर्व्याय च सूर्ण्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः पर्ण्याय च पर्णशल्याय च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमोपगुरमाणाय च विघ्नते च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आख्यदते च प्रख्यदते च ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो विक्षेणकेभ्यो देवानागुं हृदयेभ्यः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो विचिन्वत्केभ्यो देवानागुं हृदयेभ्यः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आनिर्हतेभ्यो देवानागुं हृदयेभ्यः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमः आनेवत्केभ्यो देवानागुं हृदयेभ्यः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम द्रापे अंधसस्पते दरिद्रन्नीरलोहित येषां पुरुषाणाम् येषां पशूनां माभेर्मा रोमो येषां किञ्चना ममतु ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृण जीवसे ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम इमागं रुद्राय तपसे कवर्तिने क्षयत्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे यस्मिन्ननातुरम् ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम मृणालो रुद्रो तनो मयस्कृधि क्षयत्वीराय नमसा विधेमते यच्छञ्च योश्च मनुरायिते पिता ददश्यामः नवरुद्र प्रणीतौ ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम मानो महान्तमुतमानो अर्धकं मानो क्षन्त मुतमान उक्षितं मानोपधेयः पितरं मोतमातरं प्रियामानस्तनवो रुद्ररीर्षः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम मानस्तोकेतनये मानः आयुष्मानो गोषुमानो अश्वेषुरीर्षः वीरान्मानो रुद्रभावितोपधेर्ह विश्वन्तो नमसा विधेमते ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम आरात्ते गोघनवदपूरुषक्ते क्षयत्वीराय सुम्नमस्मेतेस्तु रक्षाचरोधिजदेव गृह्यदातन शर्म यच्छद्गुरुः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम स्तुहि श्रुतं गर्तसदैवानं मृगन्न भीममुपहत्तुमुग्रं रुडादिरुद्रेरुद्रस्तवानो अन्यन्ते अस्मन्नेव पन्तु सेनाः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम परिणो रुद्रस्य हेतर्वृणक्तपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवध्यस्तनुष्व मेध्वस्तोकाय तनयाय मृणय ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम मेढुष्टम शिवतम शिवो नः सुवना भव परमे वृक्ष आयुधं निधाय कृत्यं वसानः आचर पिनाकं बिभ्रदागहि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यभस्मन्यव पन्तुतः ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव सहस्राणि सहस्रधा बाहोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम सहस्राणि सहस्रशो ये रुद्राधिभूम्यः तेषां सहस्रयोजनेव धन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा
ओम ह्रीं ह्रीं सौः शरवण भव ओम अस्मिन् महत्यर्णवे अंतरिक्षे भव अधि तेषागुं सहस्रयोजने वधन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नीलग्रीवाश्यतिकण्ठः शर्वाधः क्षमाचराः तेषागुं सहस्रयोजने वधन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नीलग्रीवाश्यतिकण्ठः देवगो रुद्र उपश्रिताः तेषागुं सहस्रयोजने वधन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम ये वृक्षेषु सस्पिञ्जरानीलग्रीवाविलोहिताः तेषागुं सहस्रयोजने धन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम ये भूतानामधिपतयो विशिखासः कपर्तिनः तेषागुं सहस्रयोजने धन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम ये अन्येषु विविध्यन्ति पात्रेषु भवतो जनानो तेषागुं सहस्रयोजने धन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम ये पथा पथिरक्षय ऐलवृताय युधः तेषागुं सहस्रयोजने धन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः तेषागुं सहस्रयोजने धन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने धन्वानि तन्मसि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो रुद्रेभ्यो ये पृथिव्यां ये शामन्न विषवस्तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वास्तेभ्यो नमस्ते नो मृणयन्तु वेयन् विष्णो यश्च नोद्वेष्टितं भोजं भेदधामि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो रुद्रेभ्यो ये अंतरिक्षे येषां वात विषवस्तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वास्तेभ्यो नमस्ते वो मृणयन्तु ते यन् विष्णो यश्च नोद्वेष्टितं भोजं भेदधामि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम नमो रुद्रेभ्यो ये येषां वृषविषवस्तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वास्तेभ्यो नमस्ते नो मृणयन्तु ते यन् विष्णो यश्च नोद्वेष्टितं भोजं भेदधामि ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव ओम त्र्यंबकं यजामहे सुगन्धं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा ओम योरुद्रो योऽप्सुयो ओषधीषयो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु स्वाहा ओम एते सहस्रमयुतं पाशा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवेजामहे स्वाहा ओम मृत्यवे स्वाहा प्राणानां गर्धरसि रुद्रो वा विशान्तकः तेनान्नेन आप्यायस्व स्वाहा ओम नमो रुद्राय विष्णवे मृत्युर्मे पाहि स्वाहा श्री वल्ली देवसेना समेत कल्याण सुब्रह्मण्येश्वरात्मने श्री रुद्राय इमानि नमः ओम ह्रीं ह्रीं सौः शरवण भव ओम अग्ना विष्णो सजोष सेवावर्धन्तु वाङ्गिरः युम्नेवाजे विरागतम् ओम ह्रीं ह्रीं सौः शरवण भव स्वाहा स्वाहा ओम ह्रीं ह्रीं सौः शरवण भव वाजश्च मे प्रसवश्च मे प्रीतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतश्च मे सरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतश्च मे ज्योतिश्च मे सुभश्च मे प्राणश्च मे पाणश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे चक्षश्च मे बलञ्च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे अरूपुंषि च मे शरीराणि च मे ज्येष्ठीं च माधिपत्यं च मे अङ्गुश्च मे भावश्च मे वश्च मे उभश्च मे जेवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वृष्मा च मे द्राभया च मे
वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे यशश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुहृदं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपथं च मे अर्धं च वर्धश्च मे कृतं च मे कृत्युश्च मे महतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे समृच्च मे ज्ञातं च मे सुश्च मे प्रसुश्च मे सीरं च मे लयश्च मे अर्धं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सुषा च मे सुदिनं च मे ऊर्च मे सोमृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सघ्घश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मोद्भिद्यं च मे रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षतिश्च मे कुयवाश्च मे नं च मे क्षुच्च मे विहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्वाच मे मृत्तिकाच मे ग्रयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सिसिञ्च मे त्रिपुश्च मे श्यामञ्च मे रोहञ्च मे कृश्च मे आपश्च मे विरुधश्च मे औषधयश्च मे कृष्णवत्स्यञ्च मे कृष्णवत्स्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे धश्च मे एवश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे श्वनो च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अंतरिक्षं च मे इन्द्रश्च मे योश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंशश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मे वाकुंशश्च मे अन्तर्यामश्च मे इन्द्रवायुवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मंथे च मार्गणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतग्रहाश्च मे दिक्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाल्गुनीवतश्च मे हारियोजनश्च मे धुमश्च मे बर्हिश्च मे वेदिश्च मे दृष्टियाश्च मे रुचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च मे आधवनीयश्च मे आग्नेयघ्नं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे वृद्धश्च मे स्वगाकारश्च मे अग्निश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्योश्च मे शक्वैरुन्द्रज्योतिषश्च मे यज्ञेन कल्पन्तामश्च मे सामश्च मे स्तोमश्च मे दिश्च मे दीक्षा च मे तपश्च मे अतुश्च मे वदञ्च मे होरात्रयोर्वृष्ट्या बृहद्रधन्तरे च मे यज्ञेन कल्पेता गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे दित्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योही च मे पष्ठवाच्च मे पष्ठोही च मे कुक्षा च मे वशा च वरुषभश्च मे वेहच्च मे रड्वाञ्च मे देवश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च पिजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्टियश्चाद्यायनश्चान्त्यश्च भौमनश्च भुवनश्चाधिपतिश्च ॐ ह्रीं ह्रीं सौः शरवणभव स्वाहा स्वाहा
मंत्रोक्तदेवताभ्यः इदं नमः ओम इडा देवभूर्मरुयज्ञनिर्बृहस्पतिरुत्थामदानि प्रभूषुधद्विश्वे देवासु पवाचः पृथिवीमातर मामा हेकुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमतेन देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवावन्तु शोभायै पुनरो वदन्तु ओम शान्ति शान्ति शान्तिः नमः पार्वती पतये हर हर महादेव शंभो शंकर नमः शंभवे जागे भद्रात्मने हृदयाय महामय भवे जागे शंभुनमः स्वाहा नमः जागे ध्यानं सिन्दूरारुणकान्तिबिन्दुवदनं केयूरहारादिभिः दिव्यैराभरणैर्विभूषिततनुस्सर्गस्य सौख्यप्रदम् अम्बोजाभयशक्तिकुक्कुटधरम् अट्टाङ्गरागोज्ज्वलम् सुब्रह्मण्यमुपास्महे प्रणमतां सर्वार्थसिद्धिप्रदम् गाङ्गेयं बन्धिगर्भं शरवणचरितं ज्ञानशक्तिं कुमारं ब्रह्मण्यं स्कन्ददेवं गुहमलगुणम् रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं गुरुवचनमतिं कार्तिकेयं षडास्यं सुब्रह्मण्यं मयूरध्वज रथसहितं देवदेवं नमामि शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तस्फटिकमणिनिभं पार्वतीशं नमामि ततः सात्पुण्यार्थं श्रीदुर्गासूक्तहोमं करिष्ये दुर्गायै इदं नमः फोन इंदुलो ఒకసారి అక్కడ నుంచి ఫోన్ ఇయ్యాలా ఫోన్ ఇచ్చి ఓం నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః నమః ప్రకృత్యై భద్రాయై నియతాః ప్రణతాస్మతాం దుర్గే స్మృతా హరసి భీతిమశేషజంతో స్వస్థై స్మృతామతిమతీవ శుభాం దదాసి దారిద్ర్య దుఃఖ భయహారిణికా త్వదన్య సర్వోపకారకరణాయ సదార్ద్రచిత్తా ओम जातवेदसे सुनवामसोपमनाति यतो विदः तिवेदः सनः परुषदत दुर्गाणि विश्वानावेव सिन्धुं दुरितात्य स्वाहा तावद्यवर्णान् नमसाग्रन्ते वैरोचने कर्मफलेषु दुष्टान् दुर्गान् देवीं शरणमहं प्रपद्ये सुतरसे नमः स्वाहा अग्ने त्वं पालयानव्यो अस्मान् स्वस्ति भवतु दुर्गाणि विश्वाः उष्टपुत्रे बहुलान पूर्वे भवातोकायतनयाय संयो स्वाहा विश्वानो दुर्गः जातवेदस्सिन्धुन्ननावासरिताति वर्षि अग्ने प्रवन्नसातुलानो अस्माकं मोक्षवितातलो स्वाहा प्रदनाजितकं सहमानमुग्रवत्यगं भुवेव परमार्थसधस्थातो सनः परुषदति दुर्गाणि विश्वाक्षामद्देवो अभिगृतात्यग्नि स्वाहा प्रतोषिकमेत्योद्भरेषु सनाच्च होता रविश्च सत्सि स्वाञ्च आत्मे तनवं विप्रयस्मास्मभ्ये च सौभगमाय यस्व स्वाहा भर्जुष्टमेजोरिषिक्तं तवेन्द्रविष्णोरं सञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकहिमालयं स्वाहा ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् स्वाहा श्री दुर्गाम्बिकायै इमानि नमः ततः अचरिता सुब्रह्मण्याय सात्पुण्यार्थं पुरुषसूक्तहोमं करिष्ये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभोमो विश्वतो भूत्वा अग्नितिष्ठदशाङ्गुलद्विस्वाहा पुरुषाय नारायणाय नमः पुरुष एवेदकं सर्वं यद्भवतं यच्च भव्यं तदामृतत्वस्येषाणः दन्नेनाद्रोहति स्वाहा एतावानस्य महिमा ततोऽध्यायाविष्टपूरुषः पादोऽस्य विश्वाभूतानि कृपादस्यावृतस्य स्वाहा कृपादोर्भवते पुरुषः पादोऽस्यः
पुनः ततो विश्वम्यक्रामतु नाशनामशने अभिस्वाहा तस्मात् विराट जायत विराजोऽधिपूरुषः तदातोऽत्यरच्यता पश्चात् भूमिमथो पुरस्वाहा यत्पुरुषेण हविषा देवायज्ञमतन्वता सन्तोस्यासीदात्स्यं ग्रीष्मैद्धमशरद्धविस्वाहा सप्तास्यासन् परिधयः त्रिसप्तसमधः पुराः देवाय दिग्गन्तन्वानाः अबद्धन् पुरुषं पशुभ्य स्वाहा नैयज्ञं परहेशप्रोक्षन्नो पुरुषञ्जातमकृतः तेन देवा अयजन्त साध्याविषयश्चये स्वाहा तस्मात् दिग्गात् सर्वभूतः संभृतं पुरुषदास्यं पशोपस्तादुश्चक्रे वा यज्ञानो आरण्यान्याश्चये स्वाहा तस्मात् दिग्गात् सर्वभूतः सामान्यज्ञरे छन्दाकुंशज्ञरे तस्मात् तस्मादजायत स्वाहा तस्मादिश्वाजायुता यज्ञेशो भजातः कावोहज्ञरे तस्मात् जाता अजावय स्वाहा यत्पुरुषं यतधो यथा कल्पयन् भैरवस्य नो बाहुरूपादाक्ष्यते स्वाहा ब्राह्मणोऽस्य मुखमासीत् बाहुराविद्यः कृतः पूर्वतदसेन्द्रैष्यः शूद्रो जायत स्वाहा चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुर्जायत स्वाहा नाभ्या आसीदन्तरिक्षं श्रेष्ठोऽप्यो समवर्तत अभ्यां भवत्यश्रोत्रातो तथा लोकाकम् अकल्पयन् स्वाहा वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु तारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदमेलास्ते स्वाहा धाता पुरस्तात् यमुदाजहार शक्रः प्रविद्वान् पुरुषश्चतस्रः तमेवं विद्वान् मुक्तये भवति नान्यः पन्थायनाय विद्यते स्वाहा ओम यज्ञेन यज्ञमयजन्त देवाः तान् सर्वाणि प्रथमान्यासन् देहनागं महिमानः सजन्ते यत्र पूर्वे सात्